शुभं करोति कल्याणम् आरोग्यं धनसम्पदगा शत्रुबुद्धिविनाशाय दीपज्योतिर्नमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिविनाशाय दीपज्योतिर्नमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिविनाशाय दीपज्योतिर्नमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिविनाशाय दीपज्योतिर्नमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदगा शत्रुबुद्धिविनाशाय दीपज्योतिर्नमोऽस्तु ते नमोऽस्तु ते नमोऽस्तु ते नमोऽस्तु ते नमोऽस्तु ते नमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदगा शत्रुबुद्धिविनाशाय दीपज्योतिर्नमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिविनाशाय दीपज्योतिर्नमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिविनाशाय दीपज्योतिर्नमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिविनाशाय